वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते प्रथमतः सर्वेषां स्वागतं व्याहरामि। अहं SLP आञ्जनेय शर्मा। अद्य उभयगतिरिह भवति इति परिभाषाम् अध्यापयामि। परिभाषाध्यापनात् प्राक् पाठस्य ये मुख्याः अंशाः सन्ति तान् प्रथमतः सूचयामि। तत्र उभयगतिरिह भवति इति परिभाषायाः अवतारिकाग्रन्थविवरणं, परिभाषार्थः, अवतारिकाग्रन्थोक्तशङ्कासमाधानञ्च अत्र परिभाषायां ज्ञापकम्। उभयगतिः इत्यादि कथं निर्णीयते इत्युक्ते कुत्र उभयगतिः कुत्र उभयगतिर्न इत्यादि कथं निर्णीयते। बहुगणवतु डति संख्या इति संख्यासंज्ञासूत्रस्य भाष्ये उल्लिखिता इयं परिभाषा। अत्र कृत्रिमाकृत्रिमन्याय विषये कैयटाशयः, उपसंहारः एते मुख्याः अंशाः। प्रसंगवशात् ये अपेक्षिताः विषयाः तान् अपि सूचयामि। अत्र किञ्चिदिव उपोद्घातः। पूर्वं किं जातम् इति स्मारयामि। पूर्वं ज्ञातस्य अंशस्य स्मरणद्वारा उत्तरपाठे प्रविशामः। तत्र पूर्वम् अनेकान्ताः अनुबन्धाः, एकान्ताः इत्युक्ते एकान्ताः अनुबन्धाः, नानुबन्धकृतमनेकाल्त्वं, नानुबन्धकृतमनेजन्तत्वं, नानुबन्धकृतमसारूप्यम् इति पञ्चपरिभाषाः अस्माभिः अधीताः, सम्यक् ज्ञाताः। तासां परिभाषाणाम् अनुबन्धपञ्चकम् इति व्यवहारः अस्ति। तत्र अनेकान्ताः अनुबन्धाः इत्यत्र अनुबन्धपदमस्ति। एकान्ताः इत्यत्र यद्यपि नास्ति तथापि अस्माभिः योजनीयम् एकान्ताः अनुबन्धाः। अनन्तरं नानुबन्धकृतमनेकाल्त्वम् इत्यत्र अनुबन्धपदमस्ति। नानुबन्धकृतमनेजन्तत्वम् इत्यत्राप्यस्ति। नानुबन्धकृतमसारूप्यम् इत्यत्रापि अनुबन्धपदमस्ति। अतः अनुबन्धपद घटितत्वात् आसां परिभाषाणाम् अनुबन्धपञ्चकम् इति पदेन व्यवहारः तत्र तत्र दृश्यते। अतः एतादृश अनुबन्धपञ्चकशब्दशब्दिताः परिभाषाः अस्माभिः एतावत्पर्यन्तं ज्ञाताः। इतः परम् उभयगतिरिह भवति इति परिभाषां ज्ञास्यामः। अत्र परिभाषायाः अवतारिकाग्रन्थविचारः। परिभाषेन्दुशेखरे परिभाषायाः अवतारिकाग्रन्थः एवं दृश्यते। ननु संख्याग्रहणे बह्वादीनाम् एव ग्रहणं स्यात्। प्रकरणस्य अभिधानियामकत्वसिद्धात् कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्पर्चयः इति न्यायात्। अस्ति च अत्र प्रकृते बह्वादीनां संख्यासंज्ञा कृता इति ज्ञानरूपं प्रकरणं, न तु लोकप्रसिद्ध एकद्वियादीनाम् इत्यत आह उभयगतिरिह भवति इति परिभाषेन्दुशेखरे नागेशभट्टैः दत्तः अवतारिकाग्रन्थः अयम्। इदानीम् अस्य अभिप्रायं ज्ञास्यामः। तत्र संख्या इति पदं लोके दृश्यते। तत्र एक, द्वि, त्रि इत्यादि शब्दाः ये गणने प्रसिद्धाः वर्तन्ते तेषां संख्या इति प्रसिद्धिरस्ति लोके। पाणिनिः
बहुगणवतुडति संख्या इति सूत्रेण बहुगणवतु प्रत्ययान्तस्य डति प्रत्ययान्तस्य च संख्या संज्ञां कृतवान् पाणिनिः। तथा च इदानीं संख्या शब्दः नानार्थकः जातः। लोकप्रसिद्ध एकद्व्यादि संख्या बोधकः एवं बहुवादि बोधकः इति नानार्थकः जातः। यदा नानार्थक शब्दः प्रयुज्यते तत्र श्रोतॄणां संदेहो भवति, कम् अर्थं बोधयितुम् इमं शब्दम् उच्चरितवान् ग्रंथकर्ता अथवा उच्चारयिता, केन तात्पर्येण इमं शब्दम् उच्चरितवान्, किमर्थ तात्पर्येण उच्चरितवान् इति संदेहः भवति श्रोतॄणां। तादृशस्थले वक्तृतात्पर्य निर्णयोपायाः केचन परिगणिताः भर्तृहरिणा वाक्यपदीये। परिगणना परौ द्वौ श्लोकौ स्तः, तान् इदानीं पठामि। संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिंगं शब्दस्यान्यस्य सन्निधिः सामर्थ्यं औचिति देशः कालो व्यक्तिः स्वरादयः शब्दार्थस्य अनवच्छेदे विशेषस्मृति हेतवः इति श्लोकद्वयम्। शब्दार्थस्य अनवच्छेदे, नानार्थक शब्द अर्थस्य अनवच्छेदे निर्णयाभावे संदेहे सति विशेषस्मृति हेतवः विशेषार्थ विषयक ज्ञानजनकाः एते संयोगादयः इति तत्र कारिकाद्वयस्य अर्थः। तथा च संयोगादयः अभिधानियामकाः इति एवं वक्तृतात्पर्य निर्णायकाः इति अनेकधा व्यवह्रियन्ते संयोगादयः। इदानीं यदा संख्या शब्दः नानार्थकः इति गृहीतः तदा किं जायते, यदा संख्यापदघटितं सूत्रम् अस्माभिः दृश्यते, यथा संख्यायाः विधार्थे धा अथवा संख्याया अतिशदन्तायाः कन् इति सूत्रं यदा दृश्यते तत्र संदेहो भवति, किं संख्यापदं शास्त्रीय पाणिनीय संज्ञा सिद्धम् अर्थं बोधयति वा लोकप्रसिद्धम् अर्थं बोधयति वा इति। अस्यैव प्रकारान्तरेण व्यवहारः कृत्रिमां संख्यां बोधयति वा अकृत्रिमां संख्यां बोधयति वा इत्यपि अस्माभिः व्यवहारः कर्तुं शक्यते। कृत्रिमा अकृत्रिमा इत्युक्ते कार्येण निर्वृत्तं कृत्रिमं, तद्भिन्नम् अकृत्रिमं। पाणिनिः स्वकृत्या इत्युक्ते बहुगणवतुडति संख्या इति स्वीय व्यापारेण स्वीय प्रयत्नेन इमां संज्ञां कृतवान्। अतः एषा संज्ञा कृत्रिमा संज्ञा। पाणिनेः प्रयत्नं विना स्वतः सिद्धा या सा तु अकृत्रिमा इत्युच्यते। इदानीं बहुगणवती डतीनां संख्या इति संज्ञा कृत्रिमा संज्ञा, लोकव्यवहार एकद्व्यादीनां संख्या इति संज्ञा तु अकृत्रिमा संज्ञा लोकप्रसिद्धा। इदानीं कृत्रिमा कृत्रिमयोः द्वयोः उपस्थितौ कस्य वा ग्रहणम् इत्यपि संदेहः भवति। इदानीं संदेहे संयोगादयः तत्र निर्णायकाः वक्तृतात्पर्य निर्णायकाः भवन्ति, निर्णायकतया उपस्थिताः भवन्ति। तत्र प्रथमतः प्रकृतस्थलं परित्यज्य तत्र त्रिचतुरान् उदाहरणरूपेण प्रदर्शयिष्यामि। सशङ्खचक्रो हरिः इत्युक्ते हरिशब्दः नानार्थकः। तत्र हरिः विष्णुः सिंहः वानरः इत्यादिषु। इदानीं शब्दः केन कम् अर्थं बोधयितुं प्रयुक्तः इति
यदा सन्देहो भवति तदा सशङ्खचक्रः इति शङ्खचक्रसंयोगरूपात् तात्पर्यनिर्णायकात् हरिशब्दः विष्णुपरः विष्णुतात्पर्येण प्रयुक्तः इति निश्चीयते। एवं अशङ्खचक्रो हरिः इत्यत्र शङ्खचक्रविप्रयोगः, विप्रयोगो नाम संयोगपूर्वकः वियोगः विप्रयोगः, न तु सर्वथा सम्बन्धाभावः विप्रयोगः इति नोच्यते। इदानीम् अशङ्खचक्रो हरिः इत्युक्ते यस्य हरेः पूर्वं शङ्खचक्रसंयोगः आसीत् इदानीं सः शङ्खचक्रसंयोगं विना आगतः अथवा दृश्यते इत्युक्ते शङ्खचक्रविप्रयोगेणापि हरिशब्दः विष्णुबोधकः इति अस्माभिः ज्ञायते। एवं मित्रं भाति मित्रो भाति इत्यत्र लिङ्गम् अर्थविशेषनिर्णायकं भवति। एवं रीत्या सर्वेषां तात्पर्यनिर्णायकानाम् उदाहरणानि अन्यतः अस्माभिः ज्ञातुं शक्यन्ते। तत्र संयोग विप्रयोग साहचर्यादिवत् प्रकरणमपि शब्दस्य अनेकार्थस्य अर्थविशेषे तात्पर्यग्राहकतया अङ्गीकृतम्। तथा च बहुगणवतुडति संख्या इति बह्वादीनां संख्यासंज्ञा कृता इति ज्ञानरूपस्य प्रकरणस्य इह विद्यमानत्वात् संख्यापदेन बह्वादीनामेव ग्रहणं स्यात् न तु एकदविप्रभृतीनां। प्रकरणस्य अर्थविशेषे तात्पर्यग्राहकत्व नियमजन्यः कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसंप्रत्ययः इति न्यायोऽपि अत्र अनुकूलः। तत्र संयोगादिषु मध्ये प्रकरणमपि अभिधानियामकम्। इदानीं यावन्तः अर्थाः तावन्तः अभिधाशक्तयः सन्ति। इदानीम् अभिधां नियमयति संयोगादिकम्। भवता अयमेव अर्थः बोद्धव्यः न अन्यः अर्थः इति एवं नियमयति इति स्वीकुर्मः। इदानीं प्रकरणम् अभिधानियामकं। प्रकरणम् इत्युक्ते क्वचित् दृश्यते वक्तृश्रोतृबुद्धिस्थता। इदानीं वक्ता कंचन विशेषम् उपस्थापयति, कंचन अर्थं बोधयति अथवा कांचन कथां बोधयति, श्रोता च शृण्वन् अस्ति। इदानीं मध्ये यदि नानार्थकपदानि आगच्छन्ति तत् सन्दर्भानुसारेण अयमेव अर्थः इति निश्चीयते। तत् प्रकरणात् निश्चयः। वक्तुः श्रोतृश्च बुद्धौ स एव अर्थः विपरिवर्तमानः वर्तते इति कृत्वा प्रकरणं तात्पर्यनिर्णायकम् इति स्वीक्रियते। एवं अत्र उच्यते ज्ञानरूपम्। अत्र ज्ञानरूपम् इत्युक्ते ज्ञानरूपं प्रकरणम्। अत्र अस्मिन् शास्त्रे बह्वादीनां संख्या संज्ञा कृता पाणिनिना इति ज्ञानं वर्तते श्रोतॄणां। तादृशज्ञानमेव प्रकरणं। तादृशप्रकरणस्य विद्यमानत्वात् संख्यापदेन बह्वादीनाम् एव उपस्थितिर्भवति। यदा संख्यापदं श्रूयते तदा बह्वादीनामेव उपस्थितिर्भवति न तु एकदविप्रभृतीनाम्। ततश्च अत्र कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसंप्रत्ययः। यत्र कृत्रिमः अकृत्रिमः उभयञ्च दृश्यते तत्र कार्यसंप्रत्ययः कार्यविज्ञानं कृत्रिमे एव कार्यं भवति इति निश्चयः पाणिनीयानां भवति। तथा च इदानीं कृत्रिमसंख्यावाचकादेव संख्यावाचकस्यैव संख्याप्रदेशेषु ग्रहणम् इति बुद्धिर्भवति। तथा च किं जातं संख्याया विधार्थे धा इत्यादि। अतः संख्याया विधार्थे धा इत्यादिना कृत्रिमेभ्यः बहुप्रभृतिभ्यः एव धा प्रत्ययः स्यात्। बहुधा इत्यादिरेव भवति न तु एकादिभ्यः अकृत्रिमेभ्यः। तेन एकधा द्विधा त्रिधा इत्यादि न सिद्ध्येत् इति एवं दोषः अथवा एवं शंका अस्माकं मनसि उपस्थिता वर्तते। तादृश शंका समाधानपरतया अवतारिता एषा परिभाषा
उभयगतिरिह भवति इति। तत्र पदानाम् अर्थं स्वीकुर्मः। इदानीं परिभाषार्थः अवतारिकाग्रन्थोक्त शङ्का समाधानञ्च। अत्र प्रथमतः उभयगतिरिह भवति, इह इत्यस्य पाणिनीयशास्त्रे इत्यर्थः। गतिः इत्यस्य ज्ञानम् इत्यर्थः। कथं गतिः इत्यस्य ज्ञानम् इत्युक्ते ये गत्यर्थाः ते बुद्ध्यर्थाः इति न्यायः वर्तते। तन्यायानुसारेण गत्यर्थक गमुधातोः ज्ञानार्थकोऽपि भवति। अतः गतिः नाम ज्ञानम् इत्यर्थः वक्तुं शक्यते। तथा च इह पाणिनीयशास्त्रे कृत्रिमाकृत्रिमयोः उभयोः ज्ञानं ग्रहणं भवति इति परिभाषार्थः। उभयोः इत्युक्ते कृत्रिमाकृत्रिमयोः इत्यर्थः। ज्ञानं भवति इत्युक्ते ग्रहणं भवति इति पर्यवसितार्थः। तथा च सन्दर्भानुसारेण पाणिनीयशास्त्रे संज्ञावाचकपदेन कृत्रिमस्य अकृत्रिमस्य उभयोरपि ग्रहणं भवति इति परिभाषार्थः लभ्यते। एषा परिभाषा लौकिक अलौकिक उभयतात्पर्यं शास्त्रे अस्ति इति बोधयति। तेन संख्यापदेन एकदवित्रिप्रभृतीनां लौकिकसंख्यावाचकपदानाम् अकृत्रिमाणां बहुगणवतुडतीनाञ्च शास्त्रीयसंख्यावाचकपदानां कृत्रिमाणाञ्च ग्रहणं भवति इति अर्थः सिद्ध्यति। तेन संख्याया विधार्थे धा इत्यादिना उभयविधेभ्योऽपि धा प्रत्यये एकधा द्विधा त्रिधा बहुधा इत्यादि रूपाणि सिद्ध्यन्ति। अतः उभयगतिरिह भवति इत्यस्य इति परिभाषा स्वीकारेण संख्याप्रदेशेषु उभयविधसंख्याग्रहणात् एतादृशं प्रयोजनं सिद्ध्यति इत्यभिप्रायः। इदानीम् उभयगतिरिह भवति इति परिभाषा कीदृशी परिभाषा? ज्ञापकसिद्धा वा न्यायसिद्धा वा वाचनिकी वा इति ज्ञातव्यं खलु। परन्तु तत्र इयं परिभाषा ज्ञापकसिद्धा परिभाषा। किम् अत्र ज्ञापकम् इत्युक्ते संख्यायाः अतिशदन्तायाः कन् इति सूत्रे ति शदन्तपर्युदासः अस्याः परिभाषायाः ज्ञापकः। इदानीं प्रथमतः तत्सूत्रं किं करोति? संख्यावाचकात् कन्प्रत्ययः स्यात् आर्हीये अर्थे न तु तियन्तशदन्तायाः संख्यायाः। तत्र पञ्च इति सूत्रार्थः पञ्चभिः क्रीतः इत्यर्थे पञ्चन् शब्दात् संख्यावाचकात् कन्प्रत्यये क्रीतार्थे क्रन्प्रत्यये क्रीतार्थः आर्हीय अर्थेषु वर्तते। अतः कन्प्रत्यये पञ्चकः इति भवति। एवं बहुभिः क्रीतः बहुकः इति भवति। परन्तु यन्तायाः शदन्तायाश्च संख्यायाः कन् न भवति। कथम् इत्युक्ते सप्तति इति तियन्तसंख्या ति शब्दान्त संख्या। तस्मात् सप्तत्या क्रीतः इत्यर्थे कन् प्रत्ययो न भवति। परन्तु तेन क्रीतम् इति सूत्रेण ठक् प्रत्यये ठस्य इकादेशे साप्ततिकः इति भवति। एवं शदन्तायाः चात्वारिंशत्कः इति भवति। चत्वारिंशता क्रीतः इत्यर्थे चत्वारिंशत् शब्दः शदन्तसंख्यावाचकः। तस्मात् क्रीतम् इत्यर्थे ठक् प्रत्यये ठस्य इसु सुक्तान्तात् कः सूत्रेण कादेशे आदिवृद्धौ चात्वारिंशत्कः इति भवति इति स्थितिः। इदानीं यदि संख्यायाः अतिशदन्तायाः कन् इति सूत्रे कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति न्यायेन कृत्रिमसंख्याया एव यदि ग्रहणं तदा बहुकः इत्यादि भवेत्। परन्तु सप्तति चत्वारिंशत् इत्यादि शब्देभ्यः कन् प्रत्यय प्राप्तिरेव नास्ति। कुतः?
कृत्रिम संख्या संज्ञायाः अत्र अभावात् अतः तत्र प्राप्तेरेव अभावात् अतिशदन्तायाः इति पर्युदासः प्रतिषेधो वा व्यर्थः स्यात्। परिभाषायां स्वीकृतायां 70 इत्यादेरपि संख्यापदेन ग्रहणात् साप्ततिकः चात्वारिंशत्कः इत्यादौ पंचकः बहुकः इत्यादाविव अथवा बहुकः इत्यादाविव प्राप्तस्य कनः वारणाय अतिशदन्तायाः इति पर्युदासः सार्थकः। इदानीम् अन्यत्र फलं यत्र ज्ञापकं वर्तते संख्यायाः अतिशदन्तायाः कन् सूत्रे अतिशदन्तायाः इति पर्युदासः अस्यां परिभाषायां ज्ञापकः इत्युक्तम्। इमां परिभाषां ज्ञापयति इत्युक्तं। ज्ञापिते अन्यत्र फलं ज्ञापिते स्वांशे चारितार्थ्यमपि दर्शितम्। अन्यत्र फलम् अत्र बहूनि दर्शितानि तादृशफलानि अन्यत्र फलानि व्याख्यानादपि कानिचित् स्वीकृतानि। अत्र तेषां बहूनां दर्शनेन स्पष्टता भवति इति कृत्वा एवं कृतम् एवं क्रियते। तत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्म संज्ञा कर्तुः ईप्सिततमस्य कर्म इति संज्ञा विहिता। अतः कर्म इति कृत्रिम संज्ञा। कर्म यदि क्रियावाचको भवति लोकप्रसिद्ध्या तत्र स च अकृत्रिमार्थः। इदानीम् उभयगतिः अत्र वर्तते इति कृत्वा कर्तरिकर्मव्यतिहारे इत्यत्र कर्मपदेन क्रियायाः ग्रहणं भवति। इत्युक्ते अकृत्रिमायाः क्रियायाः ग्रहणं न तु कृत्रिमस्य कर्तुरीप्सिततमं कर्म इति विहितस्य। परन्तु कर्मणि द्वितीया इत्यादौ च कृत्रिमायाः कर्मसंज्ञायाः एव ग्रहणं न तु लोकप्रसिद्ध क्रियारूपार्थस्य। इदानीम् उभयगतिः भवति इत्युक्ते सर्वत्र उभयोरपि अर्थयोः कृत्रिमाकृत्रिमयोर्ग्रहणं भवति इति न मन्तव्यं। कदाचित् व्यवस्थितविभाषावत् क्वचित् कृत्रिमस्यैव ग्रहणं क्वचित् अकृत्रिमस्य ग्रहणं क्वचित् कृत्रिमाकृत्रिमयोरुभयोरपि ग्रहणम् इति एवं व्यवस्थया अत्र निर्वाहः भवति इति अस्माभिः मनसि स्थापनीयम्। एवं शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे इति सूत्रं वर्तते। तत्र करण इति कृत्रिमसंज्ञा वर्तते। साधकतमं करणम् इति सूत्रेण क्रियायाः अतिशयेन उपकारकं साधकं करणसंज्ञं स्यात् इति करणसंज्ञा विहिता। कृञ् धातोः अनप्रत्यये युट्प्रत्यये करणम् इति भवति भावार्थे क्रिया इत्यर्थः। तथा च करणशब्दस्य क्रिया इति लोकप्रसिद्धार्थः। साधकतमम् इति तु शास्त्रीयः कृत्रिमार्थः। तत्र शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे इत्यत्र करणे इत्यनेन करणपदेन किं गृह्यते इत्युक्ते क्रिया गृह्यते। क्रियैव गृह्यते न तु साधकतमम् इति। कर्तृकरणयोस्तृतीया इत्यत्र तु साधकतमस्य कृत्रिमस्य ग्रहणं। शब्दवैर कलहाभ्रकण्वमेघेभ्यः करणे इत्यत्र शब्दं करोति शब्दायते इत्येव भवति। तत्र साधकतम रूपार्थे करणशब्दः न प्रयुक्तः इति ज्ञातव्यम्। विप्रतिषिद्धञ्च अनधिकरणवाची इति अन्यत् सूत्रं वर्तते। तत्र अधिकरणपदं प्रयुक्तम्। अधिकरणपदमपि आधारोधिकरणं सूत्रेण अधिकरणसंज्ञा विहिता। सा कृत्रिमा संज्ञा। लोके अधिकरणपदस्य द्रव्यम् इत्यर्थः वर्तते। तथा च कृत्रिम अकृत्रिमयोः द्वयोरप्यर्थयोः सतोः कुत्र कस्य ग्रहणम् इत्युक्ते सप्तम्यधिकरणे च इत्यत्र कृत्रिमस्य अधिकरणस्य ग्रहणं। विप्रतिषिद्धञ्चानधिकरणवाची इत्यत्र तु अधिकरणशब्दः अकृत्रिम द्रव्यार्थकः भवति। पूर्णगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इति
सूत्रे गुणशब्दः प्रयुक्तः। तत्र गुणशब्दः शौक्ल्य इत्यादि, शौक्ल्य करौष्ण्य इत्यादि केवल गुणवाचकः, शुक्ल इत्यादि गुणविशिष्ट गुडिवाचकः एवं लोके प्रसिद्धः वर्तते। अदेङ्गुणः इति सूत्रेण ह्रस्वाकार एकार ओकाराणां गुण इति संज्ञा कृता पाणिनिना। तथा च गुणशब्दः कृत्रिमार्थकः अकृत्रिमार्थकश्च वर्तते। अत्र कस्य ग्रहणम् इत्युक्ते पूर्णगुणसुहितार्थ इत्यत्र तु अकृत्रिमगुणस्य ग्रहणम्। अत एव कौमुद्यादिषु काकस्य कार्ष्ण्यं, ब्राह्मणस्य शुक्लाः दन्ताः इत्यादि उदाहरणतया दत्तं। न तु तत्र सत्त्वे निविशते पैति इत्यादिना भाष्यकारेण गुणस्य लक्षणम् उक्तं। वोतो गुणवचनादिति सूत्रे गुणशब्दस्य कः अर्थः इत्युक्ते सत्त्वे निविशते पैति इत्यादिना किञ्चित् लक्षणम् उक्तं। तादृशलक्षणलक्षितः अकृत्रिमः गुण एव गृह्यते। उपैत्यन्य जहात्यन्य दृष्टो द्रव्यांतरेष्वपि वाचकः सर्वलिंगानां द्रव्यादन्यो गुणस्मृतः। महाभाष्ये भवतो गुणवचनात् इति सूत्रे अत्र वर्तते। एतादृश एवं सत्त्वे निविशते पैति इत्याद्यपि एतादृश गुणलक्षणलक्षितः अकृत्रिमः गुणः गृह्यते पूर्णगुण इत्यादि सूत्रे। न तु अदेङ्गुणः इति कृत्रिमः। एवं नदीभिश्च इति सूत्रं वर्तते। अत्र नदी पदं वर्तते। तत्र नदी इति यूस्त्रियाख्यौ नदी इति सूत्रेण कृत्रिमा संज्ञा वर्तते। लोके नदी शब्दः नदी सामान्यं वा नदी विशेषान् वा बोधयति लोकप्रसिद्धार्थः। अत्र कस्य ग्रहणम् इत्युक्ते प्रथमतः नदीपदेन स्वरूपस्य ग्रहणं नास्ति इति शब्दसंज्ञात्वात्। अत्र यूस्त्रियाख्यौ नदी सूत्रेण शब्दसंज्ञा कृता। स्वं रूपं शब्दस्य शब्दसंज्ञा इत्युक्तत्वात् अत्र स्वरूपस्यैव ग्रहणं प्राप्नोति, न तु केवलं स्वरूपस्य अग्नेर्ढक् इत्यादाविव स्वरूपस्य ग्रहणं न। परन्तु नदी संज्ञकानां गौर्यादीनां ग्रहणं भवति वा इत्युक्ते तदपि न। बहुवचन निर्देशात् यदि नदी संज्ञक शब्दः विवक्षितः तदा आण्नद्याः इत्यादाविव एकवचन निर्देश एव पर्याप्तः। किमर्थं नदीभिः इति बहुवचनं? बहुवचन निर्देशात् गौर्यादि शब्दानां नदी संज्ञकानां ग्रहणमपि न, किन्तु अर्थस्य ग्रहणं कर्तव्यं। परन्तु तत्र नदीभिश्च सूत्रं किं करोति? संख्यावाचकं नदीभिः सह समस्यते इति। इदानीम् अर्थेन सह कथं समासः? असंभवात् लक्षणया तदर्थ बोधक शब्दैः सह समासः इति वक्तव्यं। तत्रापि न केवलं नदी विशेषवाचकाः गोदावर्यादि शब्दा एव गृह्यन्ते, किन्तु नदी सामान्यवाचकाः अपि। तेन सप्तगोदावरं, पञ्चनदं, सप्तसरितम् इत्यादि सर्वं सिद्ध्यति। एवं नदी पौर्णमास्याग्रहायणीभ्यः इत्यत्र स्वरूपस्य ग्रहणं न संज्ञायाः, पौर्णमास्यादीनां पृथग्ग्रहणात्। नदी पौर्णमास्याग्रहायणीभ्यः इत्यत्र स्वरूपस्यैव ग्रहणं न संज्ञायाः। कुतः? पौर्णमास्यादीनां पृथग्ग्रहणात्। यदि नदी संज्ञकानां ग्रहणं पौर्णमास्यादीनां ग्रहणं व्यर्थम्, अतः ज्ञायते अत्र स्वरूपस्यैव ग्रहणम् इति। एवं मिदेर्गुणः इत्यादौ गुणशब्देन कृत्रिमस्यैव अदेङ्गामेव ग्रहणं, कृत्रिमाकृत्रिमयोः कृत्रिमस्यैव ग्रहणम् इति न्यायात्। तथा च इदानीम् उभयगतिरिह भवति इति परिभाषाश्रयणेन किं कृतं? क्वचित् केवलं कृत्रिमस्यैव ग्रहणं, क्वचित् अकृत्रिमस्यैव ग्रहणं, क्वचित् उभयोरपि ग्रहणम् इति सर्व प्रयोग साधुत्वं, येषां प्रयोगाणां साधुत्वम् इष्टं तेषां सर्वेषामपि साधुत्वं रक्षितं भवति। एतदेवोक्तं मूले संख्यायाः अतिशदन्तायाः इति निषेधः
अस्याः ज्ञापकः न हि कृत्रिमा संख्या तियन्ता शदन्ता वा अस्ति। इदानीं केवलं कृत्रिमसंख्या स्वीकृता चेत् तत्र बहु गण वतु डति इत्यत्र तियन्तसंख्या वा शदन्तसंख्या वा नास्ति। डति इति डति प्रत्ययान्ते कति शब्दः यद्यपि त्यन्तसंख्या स्यात् परन्तु अर्थवान् त्यन्तशब्दः स्वीकार्यः, अर्थवत्यन्तः। परन्तु अयं डति प्रत्यये ति अनर्थकः इति कृत्वा तस्य ग्रहणं न भवति। तथा च अर्थवत्यन्तस्य त्यन्तायाः संख्यायाः कृत्रिमायाः असम्भवात् अतिशदन्तायाः इति पर्युदासः इमां परिभाषां ज्ञापयति। तेन कर्तरिकर्मव्यतिहारे कण्वमेघेभ्यः करणे विप्रतिषिद्धञ्चानधिकरणवाचि इत्यादौ लौकिक क्रियाद्रव्याद्यवगतिः इति मूले एवमेव उक्तम्। कुत्र उभयगतिः, कुत्र कृत्रिमस्य गतिः, कुत्र अकृत्रिमस्य गतिः इति कथं निर्णयः इति शङ्का सर्वेषां मनसि वर्तते। इत्थञ्च कुत्र उभयगतिः, कुत्र च अकृत्रिमस्य ग्रहणं, कुत्र च कृत्रिमस्यैव इत्यत्र लक्ष्यानुसारि भाष्यकारादिव्याख्यानमेव शरणम्। अतएव आम्रेडिति शब्देन कृत्रिमस्य तस्य परमाम्रेडितम् इति विहितस्यैव ग्रहणं। कुत्र नाम्रेडितस्यान्त्यस्य तु वा इत्यादिषु यत्र आम्रेडिति शब्दः वर्तते तत्र तस्य परमाम्रेडितम् इति सूत्रेण विहित यस्य आम्रेडितसंज्ञा विहिता तस्यैव ग्रहणं, न तु आम्रेडितं द्विस्त्रिरुक्तम् इति कोशोक्तस्य द्विः त्रिः घुष्टस्य शब्दस्य अकृत्रिमस्य आम्रेडितशब्देन ग्रहणं नास्ति इति इत्युक्ते इदानीं समाधानं तु लक्ष्यानुसारि भाष्यकारादिव्याख्यानम् आश्रित्यैव निर्णयः कर्तव्यः, न तु स्वतन्त्रतया अस्माभिः इत्येव तस्य समाधानम्। एतदेव उक्तं मूले। तत्र क्व उभयगतिः, क्व अकृत्रिमस्यैव, क्व कृत्रिमस्यैवेत्यत्र लक्ष्यानुसारि व्याख्यानमेव शरणम्। अतएव आम्रेडिति शब्देन कृत्रिमस्यैव ग्रहणं, न तु द्विस्त्रिर्घुष्टमात्रस्य, न तु द्विस्त्रिर्घुष्टमात्रस्य इति मूले उक्तम्। इदानीं इयं परिभाषा कुत्र वर्तते, कुत्र भाष्ये उल्लिखिता वर्तते? यतोहि भाष्यवार्तिकयोः उपनिबद्धत्वम् अपेक्षितं, तादृशा एव परिभाषाः अत्र व्याख्यायन्ते इति मूलकृता प्रतिज्ञा च कृता वर्तते। अतः कुत्र इयं परिभाषा, कस्मिन् भाष्ये अथवा कस्य सूत्रस्य भाष्ये इयं परिभाषा उल्लिखिता वर्तते इति अस्माभिर्ज्ञातव्यं। तदर्थमुच्यते बहुगणवतु डति संख्या इति संख्यासंज्ञासूत्रभाष्ये इयं परिभाषा स्पष्टतया निर्दिष्टा वर्तते। इदानीं तथा हि बहुगणवतु डति संख्या इति सूत्रे वार्तिककारेण तत्र उक्तम्, अत्र संख्या ग्रहणमपि कर्तव्यम् इति वार्तिककारेण उक्तम्। अन्यथा शास्त्रे यत्र संख्यापदं श्रूयते तत्र केवलं बह्वादीनामेव ग्रहणम् अथवा बह्वादीनामेव उपस्थितिर्भवति, लौकिकसंख्यायाः एकदव्यादेः ग्रहणं न सिद्ध्यति इत्यभिप्रायेण संख्याग्रहणं कर्तव्यम् इति वार्तिककारेण उक्तम्। अक्रियमाणे हि संख्याग्रहणे एकाधिकायाः संख्यायाः संख्या इत्येष सम्प्रत्ययो न स्यात्। श्रोतॄणां हो एकाधिकाः शब्दाः संख्यावाचकाः इति ज्ञानं न भवेत्। किं कारणं? कृत्रिमत्वात्। बह्वादीनां कृत्रिमा संज्ञा, कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययो भवति। यथैव तर्हि अर्थात् प्रकरणाद्वा लोके कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययो भवति, एवम् इहापि प्राप्नोति इत्युक्तं। तत्र मया पूर्वमेव उक्तं खलु, कृत्रिमा इत्युक्ते कार्येण निर्वृत्तं कृत्रिमं, तद्भिन्नम् अकृत्रिमम् इति। पाणिनिकृत्या निर्वृत्ता संज्ञा बह्वादीनां संख्या संज्ञा,
तादृश तत् कृतिं विना निष्पन्ना तु एकादि संख्या एवं यत्न तत्तु न विस्मर्तव्यम्। इदानीम् अर्थात् प्रकरणाद्वा लोके कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रचयो भवति इति उच्यते खलु। तत्र यदा नानार्थकशब्दाः प्रयुज्यन्ते यथा स्थाणुं भज भवच्छिदे इत्युक्ते तत्र भवच्छेदनं संसार बंध विमुक्तिरूप फलं दातुं प्रभवति कः स्थाणुः। स्थाणुशब्दः नानार्थकः। स्थाणुः इत्युक्ते केवलं दारुविशेषः ईश्वरः परमेश्वरः। इदानीं भवबन्धच्छेदनसामर्थ्यं भवबन्धच्छेदनरूपप्रयोजनं च परमेश्वरात् भवति, न तु केवलं दारुपदार्थात् न भवति। अतः अर्थात् स्थाणुशब्दस्य अर्थः परमेश्वरः इति निश्चीयते। तत्र एवं गोपालकमानया इति प्रयुज्यते कदाचित्। गोपालक इति कस्यचित् संज्ञा, रूढसंज्ञा। कश्चन गाः पालयति, सः गोपालकः। इदानीं गोपालकमानया इत्युक्ते सद्यः यस्य गोपालक इति संज्ञा कृता तस्यैव प्रथमतः स्फूर्तिर्भवति प्रकरणवशात्। एव अन्यथा अन्यदुदाहरणं पश्यामः। सैन्धवमानया इति वर्तते। तत्र भोजनप्रकरणे सैन्धवमानया इति प्रयुज्यते चेत् सैन्धवशब्दात् तु लवणरूपार्धप्रतीतिर्भवति। युद्धप्रकरणे अश्वरूपार्धप्रतीतिर्भवति। सैन्धवशब्दः नानार्थकः। सिन्धोः समुद्रादुत्पन्नः सैन्धवः चेत् लवणः, सिन्धुदेशे उत्पन्नः अश्वः सैन्धवः अश्वविशेषः। अतश्च सैन्धवशब्दः नानार्थकः। प्रकरणात् लवणरूपार्धबोधको वा लवणरूपार्धे प्रयुक्तो वा अश्वरूपार्धे प्रयुक्तो वा इति ज्ञातुं शक्यते। तथा च एतदभिप्रायेण उक्तम् अर्थात् प्रकरणाद्वा लोके कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रचयो भवति। एवं इहापि प्राप्नोति, इह शास्त्रेपि एवमेव प्राप्नोति। कुतः? जानात्यसौ बह्वादीनाम् इयं संज्ञा, इयं संख्यासंज्ञा कृता इति एकदेशिना पृष्टे सति भाष्यकारेण समाधानमुक्तं। न यथा लोके तथा व्याकरणे। यथा लोके भवति तथा व्याकरणे न भवति। व्याकरणे तु कथं भवति? उभयगतिः पुनरिह भवति इति समाधानमुक्तम्। उभयगतिरिह भवति इत्युक्त्वा अनन्तरम् अन्यत्रापि न अवश्यमिहैव इत्युक्ते संख्याप्रदेशेष्वेव उभयगतिः इति न, अन्यत्रापि उभयगतिर्भवति। कृत्रिमाकृत्रिमयोरुभयोः गतिर्भवति। कथं? कर्तुरीप्सिततमं कर्म इति कृत्रिमा कर्मसंज्ञा। कर्मप्रदेशेषु च कर्मपदघटित विधिसूत्रेषु उभयगतिर्भवति। कर्मणि द्वितीया इति कृत्रिमस्य ग्रहणं, कर्तरि कर्मव्यतिहारे इति अकृत्रिमस्य। अथवा आचार्य प्रवृत्तिर्ज्ञापयति भवति एकाधिकायाः संख्यायाः संख्याप्रदेशेषु संख्यासंप्रत्ययः इति। यदयं संख्यायाः तिषदन्तायाः कन्निति तिषदन्तायाः प्रतिषेधं शास्ति इति उपायान्तरम् उक्तवान्। अथवा महतीयं संज्ञा क्रियते, संज्ञा च नाम यतो न लघीयः। अत्र अवधानं दातव्यं। संज्ञा इति तथा संज्ञया भाव्यं यतः लघीयः अन्यन्न भवति तादृशं लघु, अत्यंत लघु शब्दः संज्ञारूपेण निवेशनीयः। यथा टी घू भा इति। तस्य कुत एतत्? लघ्वर्थं हि संज्ञाकरणं। तत्र महत्याः संज्ञायाः करणे एतत् प्रयोजनं। यदा तादृश लघुसंज्ञां परित्यज्य महती संज्ञा क्रियते तत्र किञ्चित् प्रयोजनं भवति वर्तते चेदेव पाणिनिः तथा करोति। अन्वर्थसंज्ञा यथा विज्ञायेत संख्यायते अनया इति संख्या इति अन्वर्थसंज्ञा। तथा च इदानीम् एकाधिकयापि संख्यया एकाधिकया अपि संख्यायते। लोके अयम् एकः, अयम् इमौ द्वौ, इमे त्रयः इत्यादि रूपेण संख्यायन्ते। अतः एकाधिकानामपि संख्या इति सम्प्रत्ययः वर्तते इति कृत्वा संख्या इति महत्संज्ञाकरण सामर्थ्यात् उभयोरपि ग्रहणं भवति इति तृतीयं समाधानम् उक्तं
अदे अनेके उपायाः प्रदर्शिताः लौकिकसङ्ख्यायाः अपि ग्रहणार्थम्। अतश्च अत्र संख्यासंज्ञासूत्रे भाष्ये उभयगतिरेव भवति इति परिभाषा स्पष्टतया उपन्यस्ता इति एतावत्पर्यन्तं ज्ञातं। परन्तु अत्र कृत्रिमाकृत्रिमन्यायः मध्ये अस्माभिः आनीतः। कृत्रिमाकृत्रिमन्यायः नागेशेन कथं वर्णितः इत्युक्ते अभिधानियामकवशात् एकस्मिन् अर्थे अभिधायां नियमितायाम् इदानीं प्रकरणेन प्रकृते अर्थे अभिधायाः नियमनात् प्रकृतस्यैव कृत्रिमस्यैव अर्थस्य उपस्थितिः न अन्यस्य, अतः कृत्रिमाकृत्रिमन्यायः सिद्धः इति नागेशेन वर्णितः। परन्तु अत्र कैयटः अन्यथा अभिप्रैति, इदानीं तस्य अभिप्रायः अनूद्यते, अनन्तरं नागेशस्य आशयः अपि अत्र प्रदर्श्यते। बहुगणवतुडति संख्या इति सूत्रस्य महाभाष्यप्रदीपे न्यायोऽयम्, अयं न्यायः इत्युक्ते कृत्रिमाकृत्रिमन्यायः इत्थं सिद्धः। सर्वथा अभिधानयुक्तः शब्दः यदा विशिष्टे अर्थे संव्यवहाराय नियम्यते तदा तत्रैव प्रतीतिं जनयति नान्यत्र। तस्य अयं भावः। सर्वे सर्वार्थवाचकाः इति सिद्धान्तानुसारेण गुणादिपदस्य अदेङ्वाचकत्वस्यापि संभवात् वृद्धिरादैच् अदेङ्गुणः इत्यादि संज्ञाशास्त्राणि नियमार्थानि। सर्वे सर्वार्थवाचकाः इति कश्चन न्यायः। इदानीं तादृशन्यायं पुरस्कृत्य गुणशब्दः लोके प्रसिद्धम् अर्थं बोधयति, अदेङ्रूपार्थमपि बोधयति। तथा च अदेङ्रूपार्थबोधकत्वं स्वत एव वर्तते। तर्हि पाणिनिना अदेङ्गुणः इति किमर्थं सूत्रं क्रियते इत्युक्ते नियमार्थं मच्छास्त्रे गुणपदेन अदेङः एव गृहीतव्याः, वृद्धिपदेन आदैच एव गृहीतव्याः इति नियमार्थं इमानि संज्ञासूत्राणि प्रणीतानि इति तस्य कैयटस्य आशयः। अस्य मूलभूतकारिका अपि वर्तते व्यवहाराय नियमः संज्ञाया संज्ञिनि क्वचित् इति। एवं मच्छास्त्रे इत्युक्ते पाणिनिः यदा संख्यासंज्ञां करोति गुणसंज्ञां वा करोति तदा एवम् अभिप्रैति मच्छास्त्रे गुणादिशब्देन अदेङादय एव बोधनीयाः न तु रूपरसादयः इति। एतन्नियमफलितार्थकथनमेव कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति न्यायः इति कैयटस्य आशयः। नागेशभट्टास्तु एतत् न सहन्ते। तत्र संज्ञाशास्त्रान् तेषाम् अयम् अभिप्रायः, संज्ञाशास्त्राणाम् अगृहीतशक्तिज्ञापकत्वेन नियमार्थत्व असम्भवात्। सिद्धस्य अर्थस्य बोधने नियमार्थत्वम्। अस्माभिः पूर्वं तादृश अर्थः न ज्ञातः गुणादिपदानाम्। अगृहीतशक्तिज्ञापकत्वात् तेषां विधिसूत्रत्वमेव न नियमार्थत्वम्। न च सर्वे सर्वार्थवाचकाः इति न्यायेन तेषाम् अदेङादिवाचकत्वस्यापि पूर्वमेव सिद्धतया अगृहीतज्ञापकत्वं नास्ति इति न च वाच्यम्। सर्वार्थवाचकत्वसिद्धान्तस्य स्वीकारः योगिभिरेव कर्तुं शक्यते नास्माभिः चर्मचक्षुर्भिः इति अस्मद्दृष्ट्या अगृहीतज्ञापकत्वे बाधकाभावात्। तथा नास्ति भोः। इदानीं घटशब्दः सामान्यतया सर्वार्थबोधकः इति शक्तिज्ञानमस्ति इति चेत् तादृशसामान्यतः विद्यमानशक्तिज्ञानम् अर्थबोधं न जनयति। विशिष्य यत् शक्तिज्ञानं तदेव अर्थबोध। पटशब्दः पटरूपार्थे शक्तः, घटशब्दः घटरूपार्थे शक्तः इति विशिष्टशक्तिज्ञानम् अस्ति चेत् तस्मात् शब्दात् तादृशार्थ उपस्थितिर्भवति। सामान्यतः शक्तिज्ञानं कदापि अर्थबोधकं न भवति। तदेव उच्यते विशिष्य सर्वशब्दार्थज्ञानं न अस्माभिः कर्तुं शक्यते, सामान्यज्ञानं तु न बोधाय कल्पते इति नागेशभट्टानाम् आशयः।
एतदेवोक्तं मूले यत्तु संज्ञाशास्त्राणां मच्छास्त्रे अनेन शब्देन एते एव इति नियमार्थत्वं कृत्रिमा कृत्रिमन्याय बीजम् इति तन्ना तेषाम् अगृहीत शक्तिग्राहकत्वेन विधित्वे संभवति नियमत्व अयोगात्। अपि च तत्र एकोऽपि न्यायः विधि नियम संभवे विधिरेव ज्यायान् इति परिभाषा अपि अन्यत्र वर्तते। विधित्व स्वीकार एव उचितः। सर्वे सर्वार्थवाचकाः इत्यभ्युपगमोऽपि योगिदृष्ट्या न तु अस्मद्दृष्ट्या विशिष्य सर्वशब्दार्थज्ञानस्य अशक्यत्वात् सामान्यज्ञानं तु न बोधोपयोगी इति। इदानीं ततश्च एवं रीत्या अत्र उभयगतिरिह भवति इति परिभाषा विषये ये अंशाः परिभाषेन्दुशेखरे व्याख्याताः एवं केचन अंशाः तद्व्याख्यातृभिः प्रकटिताः ते सर्वेपि अस्मत् समयानुसारं अत्र उपवर्णिताः ते सर्वेपि अस्माभिः ज्ञाताः इति चिन्तयामि। अत्र उपसंहरामि। अनन्तरपाठे वयं मिलामः। धन्यवादाः।